रज संसर्गे स्थित मेहद वरम रक्त स्थितिशरणभ्य मंधान दधदपी सदा मंदगति काम विधत् कामशरणयुग्श्रिय जटाला मञ्जीरस्फुरगरुणरत्नां शुणिकरैर्निशीदन्ते मध्ये न खरुचिझरि गाङ्गपयसां जगत्राणं कर्तुं मम जननिकामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगली तुलाकोटि त्वन्द्वक्वनितफणिताभीतिवचसोर्विनम्रं कामाक्ष विसृमरमहःपाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्द्रीचरणयोः भवानी द्रुह्येतां भवनि बीडितेभ्यो मम मुहुस्तमो व्यामोहे भ्यस्तव जननि कामाक्षि चरणौ जय और लाख शाबिन घुस पूरे न कुटीरा शोनांक वहती वा पूरे नांका कलिका पवित्री कुर्यूर न फादता लबु वफ पाटा पर गास्ते पाप प्रेसमान धुरी न फरशीबे कनम लब्धुम्ये शाम निजसी रसिका माख्रेविवसा वलंतो गोह्या तन्वन्त्यहमहमिकं माधवमुखाः बलाकामाला भिर्नखरुचिमयिभिः परिवृते विनम्रस्वर्नारिकचकचकालाम्बुधकुले स्फुरन्तः कामाक्षि स्फुटदलित बन्धुकसुहृतस्तटिल्लेखायन्ते तव चरणपाथोजकिरणाः सरागसद्वेषप्रस्रमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथङ्कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणि जपालक्ष्मीशोणो जनितपरमज्ञानलहरि विकासव्यासङ्ग विफलितजगज्यार्जगरिमां मनःपूर्वाद्रिं मे तिलकयतु कामाक्षितरस तरसतमस्त काण्डद्रोहि तव चरणपाथोजरमणः नमस्कुर्मः प्रेङ्खन्मणिकटकनीलोपलमः पयोधौ लिङ्खद्भिर्नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणायप्रबलचलदौर्वानलशिखावितर्कं कामाक्ष सततमरुणिमे चरणयो शिवे पाशायेता मलगुनि तमह कूपकुहरे तिना दिशायेता मम हृदय पाथो जविपिने नभो मासाएताम सरस कविता रीति सरितित्वदीय कामाक्षी प्रसृत किरणौ देवि चरणौ निशक्तं श्रुत्यंते नयनमेव स तृत्वरिचिरैः समैर्जुष्टं शुद्धै रधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ता श्रितमुमे त्वदीयं कामाक्षिप्रणतशरणं नौमि चरणम्